अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरः शुचिः। ॐ केशवाय नमः। ॐ माधवाय नमः। ॐ गोविन्दाय नमः। हस्तो प्राक्षाल्या। ॐ पृथ्वी त्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारय मां देवी पवित्रं कुरु चासनम्। ॐ स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ चिद्रूपिणि महामाये दिव्यतेजः समन्विते तिष्ठते विशिखावन्धे तेजो वृद्धिं कुरुष्व मे।